येनाक्षर समाम्नायमधियम् यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं ररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आबाहुपुरुषाकारं शङ्खचक्रगदाधरं सहस्रशिरसं श्वेतं पतञ्जलिमुपास्महे। यः कर्तृसाधनः भावशब्दः भवतु इति तदानीं दोषः परिहरिष्यते इति, भवति इति भावः इति, तदानीं विप्रतिषिद्धानां धातुसंज्ञा सिध्यति यतः नाशः अपि भवति, प्रागभावप्रतियोगी भवति, अतः नाशः अपि जन्यः भवति इति तेषामपि धातुत्वं सिद्ध्यति इत्युक्तं। तदानीं वृक्षादिषु अतिव्याप्तिः आगता, वृक्षः अपि भवति। तर्हि कर्मसाधनं तत्पदं विज्ञास्यामः, कर्मसाधनः भविष्यति, भाव्यते यः सः भावः, क्रिया चैव भाव्यते स्वभावसिद्धं तु द्रव्यम् इत्युक्तम्। साध्यमानावस्थारूपां क्रियां यः वद नाम यः वदति इत्युक्ते साध्यमानावस्थापन्ना या क्रिया भाव्यते, क्रिया इति क्रियात्वेन अभिमता इति तात्पर्येण, तदानीं सः धातुः भवति नाम क्रियां बोधयति चेत् इति कर्मणि व्युत्पत्तिः उक्ता। कर्मणि व्युत्पत्तिः उक्ता चेत् तदानीं वृक्षः न भाव्यते, स्वभावसिद्धतया सिद्धतया एव भासते, साध्यत्वेन न भासते। अनन्तरं मातृत्वमपि पुत्रजन्मना भाव्यते इति, मात्रादीनामपि धातुसंज्ञा प्राप्नोति इति पुनः अतिप्रसक्तिरुक्ता। एवञ्च सर्वेषु पक्षेषु क्रियावचनो धातुः इति पक्षे वा इत्यतः वा इत्यादीनां धातुत्वं प्राप्तं, भाववचनो धातुः इति पक्षेपि तदानीमपि अतिप्रसक्तिः उद्भाविता वृक्षादीनाम्। एवं भाव्यते इति भावः इति पक्षे मात्रादीनां मातृ इत्यादि प्रातिपदिकानामपि धातुत्वं प्राप्नोति इति। अतः सर्वथा वयं प्रातिपदिकपर्युदासात् न मुच्यामहे इति उपपादितं वर्तते। तदानीम् उक्तं समाधानमुक्तं, पठिष्यति ह्याचार्यः भूवादि पाठः प्रातिपदिकाणवेत्यादि निवृत्त्यर्थः इति, तथा च पठिष्यति इत्युक्ते पाठेन धातुसंज्ञा इति, भूप्रभृतीनां पाठः, एवञ्च पाठेनैव धातुसंज्ञा वारणीया। केवलं क्रियावाचकत्वं धातुत्वम् इति चेत् आणवयति इत्यनेन आज्ञापयति इत्यर्थे क्रिया बोध्यते, अतः आणवयति इति क्रियावाचकं जातम् इति कृत्वा तस्यापि धातुत्वम् इति अतिप्रसक्तिः। केवलं पाठेनैव वारणीया,
भूप्रभृतीनां पाठः एवञ्च कर्तृसाधनः भावशब्दः भवतु इति उक्तम्। तर्हि इदं पुनः वक्तव्यं वा इति चेत् न, कथम् अनुच्यमानं गमस्यते एतेनैव अभिहितं सूत्रेण। यः अर्थः उक्तः सः अर्थः सूत्राक्षरैरेव उपलब्धव्यः, अतः सूत्राक्षरैरेव सूत्रार्थः वर्णनीयः इति कृत्वा सूत्रतः एव अयम् अर्थः लभ्यते इति प्रकारः इदानीं दर्श्यते। नेदमादिग्रहणं वदेरयम् औणादिकप्रत्ययः इयि कर्तृसाधनः, अतः भवं भुवं सत्तां वदन्ति। सत्ता इत्यनेन क्रियासामान्यं, ते धातवः इति, भुवं वदन्ति इति भूवादयः इति, तत्र स्मः। इदानीं समाधानमाः इत्युक्तं नाम इदानीं समाधानमाः इत्युक्ते इदं च समाधानं तिष्ठति इत्याशयः। एतावत्पर्यन्तं यत् समाधानम् उक्तं तत्र दोषास्ति सन्ति। एवञ्च इदानीं समाधानमाः इत्यनेन तत्र इदानीम् इति बोधनेन इदं तु वास्तविकं समाधानम् इति, नाम अग्रे पठिष्यति भाष्यकारः भूवादीनां पाठेनैव धातुसंज्ञा इति, अतः पठिष्यति इति, पठितानामेव भाववचनानां धातुसंज्ञा न अन्येषाम्। पठितानामेव इत्युक्ते इदानीं भुवं वदन्ति इति भूवादयः इत्युक्ते इदानीमपि पुनः क्रियां बोधयन्ति इति चेत् तदानीमपि दोषस्तु अस्ति एव, यतः अग्रे वक्ष्यते भाववचने धातु तदर्थप्रत्ययप्रतिषेधः इति। एवञ्च भाववचने धातु तदर्थप्रत्ययस्य स्थले पुनः अतिप्रसक्तिरस्ति, अतिव्याप्तिरस्ति, अतः ताम् अतिव्याप्तिं वारयितुं पुनः प्रतिषेधो वक्तव्यः इति अत्रापि दोषः अस्ति। अतः पठिष्यति इति तदग्रे पाठेन धातुसंज्ञा इति यद् उच्यते, केवलं पाठेनैव धातुसंज्ञा इत्यपि न, तत्र पाठेन धातुसंज्ञा अनन्तरं क्रियावाचकानां च धातुसंज्ञा इति अग्रे वक्ष्यते। अतः तदेव वास्तविकं समाधानं, वक्ष्यमाणम् एव समाधानं, समाधानम् इति बोधयितुम् इदानीं समाधानमाः इति। एवञ्च पठितानामेव भाववचनानां क्रियावाचकानां धातुसंज्ञा न अन्येषाम्। अस्त्वयमिति इति, भवति इति भूः कर्तरि क्विवस्ति न तु कर्मणि। भवति इति भूः इति भूधातोः कर्तरि क्विप् उच्यते। एवञ्च भुवं वदन्ति इति भूवादयः इति, इदानीम् आदिशब्दः नायम्, अर्थस्तु अभिन्नः एव। यो हि भवति स एव भाव्यते, यः भवति सः भाव्यते इति व्याप्तिरप्यस्ति। इत्युक्ते यः प्रागभावप्रतियोगी भवति इत्युक्ते यः उत्पद्यते, उत्पद्यते इत्युक्ते केनचिद् उत्पद्यते इत्येव वक्तव्यं, विना कारणं नोत्पद्यते। अतः घटः उत्पद्यते इत्युक्ते तत्र किञ्चित् कारणमस्ति, तत्र प्रसिद्धादिकारणं व्यतिरेके क्रिया इत्येव कारणम् इति पर्योस्यति इत्याशयः। एवञ्च भवति इति भुवं वदन्ति इत्यनेन भाव्यते इति विग्रहेपि एतदेव लभ्यते। तर्हि मात्रादिषु अतिप्रसक्तिः कथम् इत्युक्ते तदानीं भाव्यते चेदपि पाठकृत पाठेन यथा धातुत्वं तथा मात्रादीनां तन्नास्ति इति कृत्वा तत्र अतिप्रसक्तिः वार्यते। नेदमिति यो भवति स एव भाव्यते नान्यः, कर्तर्युत्पत्तिरुच्यते तथापि कर्मणि अर्थः आश्रियते। यतः यः उत्पद्यते सः केन केनचित् उत्पाद्यते इति कृत्वा नेदमिति। नेदम् आदिग्रहणम् इत्युक्तम्, आदिग्रहणम् अस्ति इत्युक्ते वकारः मङ्गलार्थः इत्युक्तम्, अतः इदानीं मङ्गलार्थकत्वम् इति यत् पूर्वम् उक्तं तत्सर्वं निरस्तमेव भवति। तदेव वदन्नस्ति वृद्धिशब्दस्य मङ्गलार्थस्य प्रयुक्तत्वात् वकारः मङ्गलार्थः न उपयुज्यते, यतः वदधातोः औणादिकप्रत्यये वादि इति जातम्,
भुवं वादयन्ति इति भूवादयः इति एवञ्च इदानीं वकारः एतदर्थः आगम आदेशे कर्तव्ये आगमकृतः अयं वकारः मङ्गलार्थः मङ्गलजनकः वा मङ्गलसूचको वा इति भूयान् विचारः पूर्वं प्रवृत्तः स सर्वोऽपि इदानीं नास्ति वृद्धिशब्दस्य मङ्गलार्थस्य प्रयुक्तत्वात् वृद्धिशब्दः आदौ प्रयुक्तः मङ्गलादीनि इत्यत्र अतः पुनः अयं नापेक्षते जायं भुवमिति जायमानमर्थं यः ये अभिदधति ते धातवः इत्यस्य जायमानम् अर्थं ये अभिदधति ते धातवः एवञ्च भाव्यते इति भावः अथवा भवति इति भावः एवम् उभयथापि क्लेशः भवतिरत्र जन्मवाची गृह्यते न तु सत्तावाची सिद्धार्थाभिधायिनां संज्ञा न भवति भवति हि इत्यनेन भूधातुना सत्तामात्रम् इति तावन्मात्रं न बोध्यते भवति हि अत्र जन्मवाची भूधातुः उत्पत्त्यर्थकः उत्पत्त्यर्थकः इति यदा स्वीक्रियते तदानीम् अत्र अर्थः सङ्गच्छते उत्पत्त्यर्थकत्वमपि रोहितो लोहितो लोहितादासीत् ढुण्ढिस्तस्य तसो सुतो भवत् इति प्रयोगे तत्र प्रसिद्धम् अस्ति तत् एवञ्च भवतिरत्र जन्मवाची गृह्यते न तु सत्तावाची इति सिद्धार्थाभिधायिनां संज्ञा न भविष्यति न भवति भाष्ये पठिष्यति हि इत्यस्य हिशब्दात् पूर्वोक्तशङ्क उपपादकत्वभ्रमं वारयति इदानीमिति इति पूर्वोक्तशङ्का इत्युक्ते एतेषां मात्रादीनां शब्दानां धातुत्वं प्राप्नोति इति तद् वार्यते कथम् इत्युक्ते मात्रादयः साध्यत्वेन न अभिधीयन्ते अतः तत् पाठेनैव धातुसंज्ञा अतः कथञ्चित् भाव्यत्वम् अस्ति चेदपि पाठाभावात् न भवति इदानीमिति एवञ्च पूर्वोक्तशङ्का उपपादकत्वं पूर्वोक्ता या शङ्का तामेव शङ्कां पुनः उपपादयन्नस्ति इति भ्रमस्तु न कर्तव्यः इति समानशब्द अतिप्रसङ्गवारणायाः भाववचनानाम् इति पठितानामेव इत्युक्ते पुनः समानशब्देषु अतिप्रसक्तिरस्ति अतः केवलपठितानामेव न पठितानां भाववचनानां नाम क्रियावचनानाम् इति द्वितीयमपि विशेषणं दत्तं केवलं पाठेन च पाठमात्रमाश्रित्य इदानीं विचारः प्रचलति अग्रे वक्ष्यमाणमर्थमेव पूर्वं कैयटः वदन्नस्ति अतः पुनः भाववचने धातौ तदर्थप्रतिषेधो वक्तव्यः इति वचनस्य वार्तिकस्य आवश्यकता एव नास्ति खलु इति न चिन्तनीयम् एवञ्च केवलपठितानामेव इति न समानशब्दातिप्रसङ्गवारणायाः भाववचनानाम् इति पठितानामेव भाववचनानामेव धातुत्वम् कर्त्र्यो भवन्ति भवन्ति इत्यतः अस्त्वयं कर्तृसाधनः भवति इति भावः इति न कश्चित् दोषः इत्यर्थः भाष्यस्य कर्त्र्यो भवन्ति पचादयः क्रियाः कर्त्र्यो भवन्ति इति वचनात् कर्तरयं प्रत्ययः भवति चेदपि भवति इति भावः इति उच्यते चेदपि चिन्ता नास्ति किमर्थं न भवति इति चेत् पूर्वमेव तत्र उक्तं वृक्षादिषु भवन्ति भवति इति भावः इत्युक्ते वृक्षादिषु अपि अतिप्रसक्तिरस्ति इत्यु अतः तद् न भवति इति अग्रिमसमाधानं सङ्गच्छते सूत्राक्षरस्य सङ्ग्रहं दर्शयति भूरिति कर्तरि अर्थस्तु अभिन्न एव इति कैयटेन उक्तम् एवञ्च कर्तृसाधनकर्मसाधनयोः अविशेषः उत्पद्यते नाम उत्पत्तिं प्राप्नोति इति वा अथवा उत्पत्तौ कर्ता इति वा अथवा उत्पद्यमानः भवति इति वा उभयथापि यः जायते इति उच्यते सः उत्पन्नः इत्युक्ते तत्र कारणम् अन्यदस्ति अस्ति इति कृत्वा कर्तरि उच्यते चेदपि कर्मणि उच्यते चेदपि
भवति इति भावः इति वा भाव्यते इति भावः इति वा उभयथापि चिन्ता नास्ति, किन्तु केवलं भवति इति भावः इति कर्तरि उच्यते चेत् पर्याप्तता नास्ति इति तदर्थं पठिष्यति ह्याचार्यः भूवादिपाठः इति यद् समाधानं वर्तते पाठेनैव, एवञ्च पाठेन एवम् उत्पत्तौ कर्ता वा अथवा उत्पद्यमानं वा इति उच्यते चेदपि क्रिया उत्पत्तौ कर्ता अथवा उत्पद्यमाना च भवति इति कृत्वा उभयथापि क्रियावाचकत्वम् इत्यर्थः लब्धम्, लब्धं चेत् पठ एवं पाठविशेषणमपि अस्ति, एवञ्च पठितानाम् उत्पत्तौ कर्तॄणाम् अथवा उत्पद्यमानानाम् अर्थानां क्रियारूपाणां यः वाचकः भवति सः धातुः इत्यर्थः लभ्यते। अत एव अर्थस्त्वभिन्न एव इति कर्तरिव कर्मणि वा, एवञ्च कर्तृसाधन कर्मसाधनयोः अविशेषः फले दोषवारणमपि समम्, न्यायप्राप्तश्च कर्तृसाधनः इति स एव अस्तु इत्याशयः। कर्मणि प्रत्ययः इति चेत् भावः इत्यत्र कर्मणि घञ् इति सामान्यतः नोच्यते, अगतिकगतित्वात् तु क्वचित् आश्रियते, हलादिशेषः इत्युक्तं, शिष्यते इति शेषः, कर्मणि घञ् इत्युक्तं, किन्तु अत्र कर्तृवाचकत्वस्य उपपत्तौ सत्याम् अनुपपद्यमानकर्मवाचकत्वस्य आश्रयणं न कर्तव्यम् इत्याशयः। भाष्ये किं वक्तव्यमिति, भाववचनाः भूवादयः धातवः इति किं वक्तव्यं, भाववचनाः भूवादयः भवन्ति इति पुनः वक्तव्यं वा इति चेत् तत्र उच्यते न वक्तव्यम् इति। भाष्ये औणादिकः बाहुलकात् सः कर्तरि ई प्रत्ययः वदधातोः, एवञ्च वदति इति वादिः, एवञ्च वदन्ति इति वादयः, भुवं वादयन्ति इति विग्रहः। मध्यमङ्गलस्य शिवशमरिष्टस्य करे इत्यादिभिरेव सिद्धत्वेन इदं नातीव उपयुज्यते इति भावः। शिवशमरिष्टस्य इत्यनेन शिवशमरिष्टस्य करे इत्यत्र शिव इति मङ्गलवाचकं पदं मध्ये अस्ति इति कृत्वा, मध्यमङ्गलं तेनैव गतं चरितार्थम् इति कृत्वा, पुनः मध्यमङ्गलत्वार्थं वकारस्य प्रयोगः न कर्तव्यः, एवञ्च अत्र वकारः भू आदयः इति स्थिते वकारः आगमः आदेशः इति अयं विचारः नास्ति, किन्तु वदधातुः इति। जायमानमिति तत्त्वेन प्रतीयमानम् इत्यर्थः, जायमानम् इत्युक्ते जायमानं केवलं यद्यत् जायमानमस्ति तत्सर्वम् इत्युक्ते पुनः वृक्षः इत्यादिषु पुनः तथैव अस्ति, एवं मातृत्वमपि जायमानं भवति इति कृत्वा पुनः अतिव्याप्तिस्तदवस्थैव भवति। अतः तत्त्वेन प्रतीयमानम् इत्युक्ते जायमानत्वे सति साध्यमानावस्थापन्नत्वेन प्रतीयमानत्वम् इति चेत् जायमानत्वे सति साध्यावस्थापन्नत्वेन प्रतीयमानत्वम् इत्युक्ते तद् मात्रादिषु तत्त्वं न सम्भवति इति कृत्वा तत्र अतिव्याप्तिः परिहृता भवति। किन्तु भाववचनत्वम् इति कयटेन योजयित्वा एतावत्पर्यन्तं व्याख्यानं कृतं, मूले तु तथा नोक्तम्। अतः भाववचने भाववचनो धातुः इति एव अस्ति एतावता मूलविचारस्तु, व्याख्यातृभिः वक्तव्यांशः पूर्वमेव नाम वक्ष्यमाणः अंशः पूर्वमेव उक्तः, अतः प्रकृते तथा अन्वयः उक्तश्चेदपि मूलानुरोधेन पश्यामश्चेत् भाववचने धातौ तदर्थप्रत्यये प्रतिषेधः, भाववचने धातौ तदर्थस्य प्रत्ययस्य प्रतिषेधो वक्तव्यः। शिष्ये किञ्च स्यात् अशति त्यात्वं प्रसज्येत तद्धि धातोर्विहितम्, आत्वं धातोर्विहितम्। शिष्ये इत्यत्र शिङ् स्वप्ने इति धातुः, तस्मात् लिटि भावे लिटि लिटः स्थाने आत्मनेपदप्रत्यये भावकर्मणोः इति, एवञ्च भावे एकवचनमेव भवति, एकवचनमेव भवति इति कृत्वा शि शीता शीता
अनन्तरं द्वित्वे शी शी ता लिटस्तजयो रेशते चित्किनेन एत्वे शी शी ए इति अनन्तरं एरनेकाच चित्किनेन एणादेशे शिष्ये इति रूपं तत्र उच्यते भाववचने धातौ भाववचनः धातुः इत्युक्ते अयं प्रत्ययः अपि भावे विहितः इति भाववचनः अस्ति इति कृत्वा अस्य प्रत्ययस्यापि धातुत्वं प्राप्नोति धातुत्वं भवति चेत् तर्हि को दोषः इत्युक्ते आदेश उपदेशे सिति उपदेशे एजन्तस्य धातोः आत्वं भवति एवं उपदेशे एजन्तस्य आत्वं सिति परे न भवति इति द्वेधा अर्थः वक्तव्यः अत्र प्रसज्य प्रतिषेधः आश्रितः एवञ्च समासः अपि यद्यपि कृतः वस्तुतः ईदृशे अर्थे अस्माभिस्तु समासः कर्तुं न शक्यते किन्तु सूत्रकारः तथा बहुत्र कृतवान् अनचि इत्यत्रापि वस्तुतः न त्वचि इति एव उच्यते प्रसज्य प्रतिषेधः इति एवञ्च घटं न आनय इत्यर्थे अघटमानय इति अस्माभिः प्रयोगः न कर्तव्यः इति उच्यते तर्हि घटं न आनय इत्येव अर्थे प्रतिषेधरूपे अर्थे पृथगेव नयः प्रयोगः कर्तव्यः किन्तु अत्र तु तथा प्रयोगः अस्ति स्वतन्त्रेच्छस्य मुनेः नियोगपर्यनियोग अनर्हत्वात् इति उच्यते एवञ्च अस्य शिष्ये इत्यत्र ता इत्यस्य स्थाने एष इति यः आदेशः कृतः तस्य यदि धातुत्वं तर्हि उपदेशे एजन्तस्य धातोः आत्वं भवति इति प्रथमवाक्यं किमर्थं प्रथमवाक्यं द्वितीयवाक्यम् इति उच्यते इति चेत् निषेधपरतया द्वितीयवाक्यम् उच्यते उपदेशे एजन्तस्य धातोः शितिपरे आत्मन् न भवति इति द्वितीयम् द्वितीयं चेत् तदानीम् अनैमित्तिकतया प्रथमवाक्येन उपदेशे एजन्तस्य धातोः आत्मन् भवति इत्येव अर्थः निषेधपरतया द्वितीयवाक्यम् उच्यते चेदपि प्रथमवाक्येन अत्र आत्मं स्यात् अतः तद्धि धातोर्विहितं तद्धि नाम आत्मं धातोर्विहितं शिष्ये इति कयते भावार्थाभिधायित्वात् प्रत्ययस्य धातुसंज्ञाप्रसङ्गात् आत्मं प्राप्नोति तद्धि अनैमित्तिकं शिति तु प्रतिषिध्यते तद्धि अनैमित्तिकम् अनेनैव वाक्यद्वयमस्ति इति अस्माभिरवगन्तव्यम् तद्धि अनैमित्तिकम् इत्युक्ते उपदेशे एजन्तस्य धातोः आत्मं भवति इति एकं वाक्यम् अनेन वाक्येन कस्यचित् निमित्तता अस्ति इति न ज्ञायते अनन्तरं शिति तु प्रतिषिध्यते अत्र द्वितीयम् एव वाक्यं वक्तव्यम् उपदेशे एजन्तस्य धातोः शितिपरे आत्मं न भवति एवं वक्तव्यम् उभयं मिलित्वा उक्तम् एवं दीक्षितैरपि अचःपरस्य यरः द्वेवास्तो न त्वचि इति एकवाक्यवद् उक्तं किन्तु तत्रापि वाक्यद्वयमेव उक्तम् एकारोच्चारणं तु यदा कर्तृकर्मणोः लकारः तदर्थं पाठस्तु न तावदस्य मनसि वर्तते पाठेन पठिष्यति अत एव तत्र पठिष्यति ह्याचार्यः इत्युक्तम् एतावता पाठः अस्य मनसि नास्ति पाठः नाम भूवादिपाठेनैव भूप्रभृतीनां पाठेन क्रियावाचकत्वेन इति अग्रे वक्ष्यति इदानीं तु केवलं भाववचनो धातुः भावं वदति चेत् सः धातुः इत्युक्ते अयं भावे प्रत्ययः ता इति लिट् एवञ्च अयमपि भावं वदति इति कृत्वा अस्यापि आत्मं प्राप्नोति अस्य मनसि तद् नास्ति अतः एकारोच्चारणं तु यदा कर्तृकर्मणोः लकारः तदर्थम् इत्युक्तम् तर्हि एकारोच्चारणं किमर्थम् इति चेत् कर्तृकर्मणोः लकारः भवति तदानीं नाम कः आशयः यदि अस्य आत्मेव भवति तर्हि सर्वदा आकारः एव भवति तर्हि आकारः एव भवति चेत् एकारोच्चारणं किमर्थम् इत्युक्ते कर्तृकर्मणोः यदा लकारः भवति तदानीम् एकारस्य श्रवणं भवतु इत्येतदर्थम् एकारोच्चारणम् एतदुपपादयिष्यते उद्योते इतोपि
एवं वदता अनेन प्रातिपदिक निवृत्त्यर्थं पाठः न आश्रितः भाववचनो धातु इति तदर्थ प्रतिषेधः वक्तव्यः इति एवं वदता अनेन प्रातिपदिक निवृत्त्यर्थं पाठः न आश्रितः प्रातिपदिकानां धातुत्व निवृत्त्यर्थं पाठः न आश्रितः प्रत्ययस्यैव प्रतिषेधः वक्तव्यः इति अयं वदन्नस्ति। वृक्षादीनां तत्त्वेन अभानादेव व्यावृत्तिस्थेः इति मन्वानः शङ्क्यते। वृक्षादीनां तत्त्वेन अभानात् वृक्षः इति क्रियात्वेन न भासते साध्यमानावस्थापन्नत्वेन। अत्र तु किं जातं भावे प्रत्ययः भावो नाम धात्वर्थः तत्र धात्वर्थः शीङ् इति शीङ् इत्यनेन साध्यमानावस्थापन्नः अर्थः बोध्यते। तदनुवादकतया यदा अयं भावे प्रत्ययः उच्यते अयमपि साध्यमानावस्थापन्नमेव अर्थं क्रियारूपं बोधयति। साध्यमाना नाम यदा पाकः इति उच्यते तदानीं तु सिद्धावस्था बोध्यते चेदपि अत्र तु साध्यावस्था एव बोध्यते इति अतः अत्र अतिप्रसक्तिरस्त्येव। एवं वदता अनेन प्रातिपदिकनिवृत्त्यर्थं पाठः नाश्रितः वृक्षादीनां तत्त्वेन अभानादेव व्यावृत्ति सिद्ध्यति। तत्त्वेन इत्युक्ते साध्यमानावस्थापन्नरूप अर्थबोधकत्वेन भानं नास्ति इति कृत्वा तेषां निवृत्तिः धातुत्वनिवृत्तिः सिद्धा एव इति मन्वानः सः शङ्क्यते भाववचने इति। भाववचने धातो तदर्थप्रत्ययप्रतिषेधः इति नो चेत् तदर्थ प्रातिपदिक प्रतिषेधः इत्यपि वक्तव्यम् इत्याशयः। तदनुच्यते भाववचने इति प्रत्ययस्य प्रत्ययान्तस्य तु उपदेशाभावात् धातुत्वेपि आत्व अप्राप्तेरिति भावः। तर्हि प्रकृते शिष्ये इत्यत्र एकारस्यैव धातुत्वम् आपाद्यते। किमिति यूकेवि शर्माभिः किमपि उक्तं प्रेषितम्? आचार्य अहं किञ्चित् अग्रे प्रक्ष्यामि। एवञ्च प्रत्ययान्तस्य धातुत्वं वा अथवा प्रत्ययस्य धातुत्वं वा इति इदानीं विचारः क्रियते। शिष्ये इत्यत्र शिष्ये इति प्रत्ययान्तसमुदायस्य शिष्ये इत्यस्य धातुत्वम् इति आपाद्यते वा त्वया अथवा शिष्ये इत्यत्र यः भावार्थे प्रत्ययः विहितः लिट् तस्य स्थाने यः ता तस्य स्थाने यः एष इदानीम् अस्य एष इत्यस्य ए इत्यस्य धातुत्वम् आपाद्यते वा इति प्रश्ने तत्र नागेशः वदन्नस्ति समुदायस्य तु अर्थात् प्रत्ययान्तः यः समुदायः वर्तते तस्य तु उपदेशत्वाभावादेव धातुत्वं व्यावृत्तम्। किमर्थं समुदायस्य उपदेशः नास्ति? उपदेशः इत्युक्ते उपदेशः इत्यनेन धातु प्रातिपदिकनिपातप्रत्यय आगम आदेशाः इति एते गृह्यन्ते। तत्समुदायः पुनः उपदेशः न भवति। तत्समुदायः उपदेशः न भवति इति कृत्वा यतः सः समुदायः कुत्रापि न उपदिष्टः शिष्ये इति शीङ् इत्युपदिष्टः एष इत्युपदिष्टः किन्तु एतत् समुदायः क्वापि न उपदिष्टः अतः धातुत्वं शिष्ये इति समुदायस्य न किन्तु तत्र विद्यमानस्य ए इत्यस्यैव धातुत्वम् इति आपत्तिः। तदानीम् आत्वं भवेत् इति। एवञ्च प्रत्ययान्तस्य तु उपदेशाभावात् धातुत्वेपि उपदेशाभावात् धातुत्वे प्यात्वा अप्राप्तेरिति भावः। यद्यपि तत्र उपदेश अभावात् धातुत्वम् अस्ति चेदपि इत्युक्तं वस्तुतः तत्र अपि इत्यनेन तस्य नास्ति इत्येव तात्पर्यम्। अत एव शब्दरत्ने प्रत्ययस्यैव अत्र धातुत्वापत्तिर्बोध्या इत्युक्तम्।
प्रत्ययस्यैव धातुत्वम् इति यतः अस्य समुदायस्य उपदेशः नास्ति उपदेशः नास्ति इति कृत्वा क्रियावाचकत्वम् अस्ति चेदपि धातुत्वम् अस्ति चेदपि इति उच्यते किन्तु क्रियावाचकसमुदायः क्रियावाची न भवति एकः एकैकस्यैव धातुत्वं तत्र समुदायस्य धातुत्वं नास्ति अशिति इति पर्युदासेन अशितः परत्वाभावात् आत्मा प्राप्तिः अतः तद्धि अनैमित्तिकम् अशचि अशिति इति वस्तुतः न्याय्यतः पर्युदासः वक्तव्यः किमर्थम् उत्तरपदार्थेन नै अन्वये अन्वेतुं योग्यता अस्ति अत्र उत्तरपदार्थे यत् किमर्थं पर्युदासस्सविज्ञेयः यत्रोत्तरपदेन नै इत्युक्तम् उत्तरपदम् इत्युक्ते समासचर्मावयवे रोढुम् अत्र समासः अस्ति वस्तुतः न्याय्यतः पर्युदासः वक्तव्यः तथापि बलात् प्रसज्य प्रतिषेधः इति व्याख्यातृभिः उक्तं लक्ष्यानुरोधात् एवञ्च अत्र पर्युदासः आश्रियते चेत् तदानीं तु अत्र कोऽपि शित्पर प्रत्ययः कोऽपि नास्ति खलु तर्हि आत्मं कथं भवति इदानीं कः अर्थः भवति षिद्भिन्ने सदृशे कस्मिंश्चित् प्रत्यये परे आत्मम् इत्यर्थः आगच्छति पर्युदासे प्रसज्य प्रतिषेधे तु उपदेशे एजन्तस्य धातोः शितिपरे आत्मं न भवति इत्येव एवञ्च पर्युदासेन अत्र अर्थः आश्रियते चेत् पर्युदासरूपः अर्थः आश्रियते चेत् तदानीं प्रकृते दोषः नास्ति खलु इति चेत् अतः एव उच्यते अत्र पर्युदासः न अनैमित्तिकम् आत्मम् अनैमित्तिकम् इत्युक्ते प्रसज्य प्रतिषेधः इति तद्धि धातोरिति आदेच इत्यत्र धातोः इति सम्बध्यते इति वार्तिककृतः अभिमानः इति भावः आदेच उपदेशेशिति इत्यत्र धातोः इति सम्बध्यते इति वार्तिककृतः अभिमानः इति उच्यते अभिमानः इत्युक्ते भ्रमः इत्यर्थः तर्हि किमर्थं तथा इत्युक्ते अत्र धातोः इति नास्ति चेदपि चिन्ता नास्ति इति नागेशस्य आशयः अत एव तत्र परिभाषेन्दुशेखरेपि तत्र धातोरित्यस्य निवृत्तेरित्यन्यत्र विस्तरः इति व्याख्यातं तेन आदेश उपदेशेशिति इत्यत्र धातोः इत्यस्य अनुवृत्तिर्नास्ति तर्हि दोषः कथं वार्यते इत्युक्ते अस्य उपदेशत्वमेव नास्ति समुदायः क्वापि न उपदिष्टः शी ए तयोः समुदायः शिष्ये इति यः जातः अयं समुदायः क्वापि न उपदिष्टः अतः तस्य उपदेशत्वाभावादेव तत्र आत्मं वार्यते इति धातोः इति नास्ति चेदपि चिन्ता नास्ति किन्तु अस्ति इति तदपि तत् तद्धि धातोर्विहितम् इति वार्तिककृता उक्तम् भाष्यकारस्तु उपदेशग्रहणबलेन तत्र धातोः इत्यस्य असम्बन्धं वक्ष्यति उपदेशपदम् अस्ति आदेच उपदेशे अशिति अतः उपदेशपदमस्ति अस्य समुदायस्य उपदेशः नास्ति अतः धातोः इति नास्ति चेदपि चिन्ता नास्ति अत्र तर्हि किं भवति इत्युक्ते अत्र तु न आत्मं शिति न इति निषेधेन शित्प्रत्ययपरत्वयोग्यः एव एजन्तः आत्मप्रवृत्ते एजन्ते एव आत्मप्रवृत्तेः इति बोध्यम् शिति न भवति इत्युक्ते शित्प्रत्ययपरत्वयोग्यतावान् यः भवति तादृशयोग्यतावान् यः धातुः नाम क्रियावाचकः भाववचनः तत्र विद्य तस्य एजन्तस्य आत्मम् इत्यर्थः इदानीं अस्य शिष्ये इत्यत्र यः ये इति वर्तते सः शित्परत्वयोग्यतावान् न किमर्थम् इत्युक्ते ततः प्रयोगे कुत्रापि शित्परत्वं नास्ति अतः शित्परत्वयोग्यतावत्त्वम् अस्ति चेदेव तथाविधस्यैव एजन्तस्य शब्दस्वरूपस्य उपदेशे विद्यमानस्य आत्मम् इदानीं ए इत्यत्र शिष्ये इत्यत्र ए इत्यत्र शित्परत्वयोग्यता नास्ति इति कृत्वा वारणं क्रियते वस्तुतः इदमपि कथं शित्पर यदि यदि अस्ति धातुत्वं तर्हि शित्परत्वयोग्यता भवेदेव प्रयोगे नास्ति इति कृत्वा समाधानं तु नातीव रमणीयम् अत एव अग्रेपि उच्यते प्रथमभावग्रहणम् इति
तस्यैव विवरणतया नागेशः शब्दरत्ने नाम हरिदीक्षितैः शब्दरत्ने वा अथवा इतरत्र वा अन्य अनभिहितक्रियावाचकत्वमेव धातुत्वम् इति एकं लक्षणम् उक्तम्। तदानीम् अन्य अनभिहितक्रियावाचकत्वम् इत्युक्ते शिष्ये इत्यत्र एकारेण अन्य अभिहितधातुत्वमेव उक्तम्। यतः प्रथमं भावं यः आह इत्युक्ते भावं यः प्रथमं आह क्रियां यः प्रथमं आह यथा धावनस्पर्धायां यः प्रथमं गच्छति इति उच्यते तद्वत् क्रियां प्रथमं यः आह भावं व्यापारं प्रथमं यः आह इत्युक्ते धातुः अस्ति शीङ् धातुः अयमपि भावम् आह अनन्तरं प्रत्ययः क्रियते येष् इति क्रियते नाम आदेशतया क्रियते अनन्तरं प्रत्ययत्वम् एवञ्च अयमपि भावम् आह किन्तु कथम् आह शीङ् इत्यनेन अयं यदा भावं वदति ततः परम् अयं ये इति भावम् आह अतः प्रथमं प्रथमवारं भावं शीङ् इत्येव आह ये इति शीङ् इत्येतत् यदा बोधयति क्रियां ततः परं तदनुवादकतया अयम् आगतः इति कृत्वा अयं प्रथमं भावं न आह नाम व्यापारे प्रथमभागम् आह इति नार्थः किन्तु व्यापारं यः प्रथमं बोधयति सः धातुः इदमेव अन्यानभिहित क्रियावाचकत्वं धातुत्वम् इत्युक्तम् अन्य अनभिहित क्रियावाचकत्वम् इति प्रकृते अन्य अभिहित क्रियावाचकः जातः अयं प्रत्ययः अतः तद् न सम्भवति इति तद् अग्रे वक्ष्यते। एवञ्च षित्परत्व योग्यत्व योग्यत्वम् इति अनेन यद्यपि उक्तं वस्तुतः तदपि न सङ्गच्छते एतदेव समीचीनं भविष्यति किमिति अन्य अनभिहितक्रियावाचकत्वम् इति तत् प्रथमं भावमाह इति अग्रे आगमिष्यति। यं विधिं प्रतीति न्यायेन एकारोच्चारणसामर्थ्यातो आत्मन्न स्यात् अतः एकारोच्चारणम् इति। तर्हि एकारोच्चारणं किमर्थम् इत्युक्ते कर्तृकर्मणोः यदा लकारः तदर्थम् इत्युक्तं तदानीम् एकारस्य श्रवणं भवतु इति इत्युक्ते एकारोच्चारणसामर्थ्यात् इत्यर्थः एकारोच्चारणम् एकारोच्चारणं किमर्थम् इत्युक्ते एकारोच्चारणसामर्थ्यात् आत्मन्न भवति। तर्हि एकारोच्चारणसामर्थ्यात् आत्मन्न भवति इत्युक्ते आदेश उपदेशेषिति इत्यत्र ये एजन्ताः धातवः पठिताः तेषाम् आत्मन्न स्यात् एकारोच्चारणसामर्थ्यमेव अस्ति अतः तत्र समाधानं वदन्नस्ति एतत् इको गुणवृद्धिः इति सूत्रेपि अस्ति अयं विचारः नाम अयं विचारः नाम ईदृशः विचारः इको गुणवृद्धि इत्यत्र किमस्ति इत्युक्ते तस्मिन् सूत्रे इकः इति किमर्थम् इति पृष्टम् इकः इति नास्ति चेत् को दोषः इकः इति नास्ति चेत् सार्वधातुकार्धधातुकयोः इति सूत्रे तस्य सूत्रस्य अर्थः कः भवति चिन्तनीयम्। सार्वधातुकार्धधातुकयोः परयोः अङ्गस्य गुणः भवति इत्यर्थः इदानीम् इक् इति इकः इति पदं तत्र सूत्रे अस्ति चेत् तद् अङ्गस्य इत्यस्य विशेषणं भवति एवञ्च तदन्तविधिः तथा च सार्वधातुकार्धधातुकयोः परयोः इगन्तस्य अङ्गस्य गुणः भवति इत्यर्थः सिद्ध्यति किन्तु तत्पदं नास्ति चेत् कः अर्थः इदानीं सार्वधातुकार्धधातुकयोः परयोः अङ्गस्य गुणः इत्यर्थः द्रष्टव्यः। तर्हि सार्वधातुक अर्धधातुकयोः परयोः अङ्गस्य गुणः इत्यर्थः यदा उच्यते तदानीं सन्ध्यक्षरस्यापि गुणः प्राप्नोति नाम ग्लै आ ति इत्यवस्थायां ग्लै आ ति इत्यवस्थायाम् अत्र सार्वधातुक अर्धधातुकयोः नाम आ इति प्रत्ययः शित्वात् सार्वधातुकम् अतः तस्मिन् प्रत्यये परे
ग्लै इत्यत्र इकः इति नास्ति, इकः इत्यस्ति चेत् इगन्तस्य अङ्गस्य गुणः इति, ग्लै इत्यत्र इगन्तत्वं नास्ति, किन्तु इकः इति नास्ति इति पक्षे तस्यापि गुणः प्राप्नोति इत्युक्तम्। अतः इग्रहणम्, किन्तु तत्र समाधानमुक्तम् उपदेशसामर्थ्यान् न भवति। उपदेशसाम नाम ग्लै इति किमर्थम् उक्तवान्? अतः तद् उपदेशसामर्थ्यात् तत्र गुणः न भवति इत्युक्तम्। तर्हि ग्लै इति उपदेशसामर्थ्यात् गुणः न भवति चेत् तर्हि तेनैव उपदेशसामर्थ्येन आत्वमपि न स्यात्, अथवा आयादयः अपि न स्युः इति प्रश्नः कृतः। इदानीं ग्लै आति इत्यवस्थायां शिप्रत्ययः परः अस्ति इति कृत्वा आत्वं न भवति, शिति न इति द्वितीयवाक्येन, शितिपरे न भवति आत्वम् इति वाक्येन, तर्हि आत्वं न भवति। न भवति चेत् इदानीम् आयादेशोऽपि न स्यात्, उपदेशसामर्थ्यात् गुणः न भवति इति उच्यते, एवं शित्परकत्वात् आत्वं न भवति इति तत्सूत्रेण उच्यते। तर्हि उपदेशसामर्थ्यादेव आयादेशः अपि न स्यात् खलु इत्युक्ते नैषदोषः इति तत्र उक्तम् इकोगुणसूत्रे। किमिति? यं विधिं प्रति उपदेशः अनर्थकः सः विधिः बाध्यते, यस्य विधेः पुनर्निमित्तमेव सः न बाध्यते इत्युक्तम्। तत्र निमित्तं भवति यं विधिं प्रत्युपदेशः अनर्थकः सः विधिर्बाध्यते, यस्य विधेः पुनः निमित्तमेव भवति। कः उपदेशः? यस्य विधेः उपदेशः निमित्तमेव भवति सः न बाध्यते, तत्र निमित्तत्वं तु भवते भवत्येव। इदानीं गुणविधिं प्रति उपदेशः अनर्थकः, यं विधिं प्रत्युपदेशः अनर्थकः, सार्वधातुकार्धधातुकयोः इति गुणविधिं प्रत्युपदेशः अनर्थकः। किमर्थम् अनर्थकः इत्युक्ते तत्र निमित्ततया एकारः नाश्रितः, एकारस्यैव गुणः भवति इति नास्ति। सार्वधातुकार्धधातुकयोः परयोः अङ्गस्य गुणः इदानीं सम्प्रति सूत्रार्थः एवमस्ति, सार्वधातुकार्धधातुकयोः परयोः अङ्गस्य गुणः, एवञ्च यं विधिं प्रत्युपदेशः अनर्थकः इत्युक्ते सार्वधातुकार्धधातुकयोः इति गुणविधिं प्रति उपदेशः इत्युक्ते ग्लै इत्यत्र ऐकारोपदेशः अनर्थकः इत्युक्ते कोऽर्थः? प्रयोजनवान् न। किमर्थं प्रयोजनवान् न इत्युक्ते तत्र ऐकारः निमित्ततया नाश्रितः, अङ्गस्य गुणः इत्युक्तम्, ऐकारः न आश्रितः। अतः यं विधिं प्रत्युपदेशः अनर्थकः इत्युक्ते गुणविधिं प्रति उपदेशः अनर्थकः, सार्वधातुकार्धधातुकयोः इति गुणविधिं प्रति उपदेशः, ऐकारस्य उपदेशः, ऐकाररूपः उपदेशो वा अनर्थकः। अतः नाम अनर्थकः इत्युक्ते तत्र निमित्ततया नाश्रितः, निमित्ततया नाश्रितश्चेत् तदानीं सः विधिर्न भवति, गुणस्य प्रवृत्तिर्न भवति। किमर्थं न भवति? तद् प्रवृत्तिं प्रति हेतुभूततया एकारः नाश्रितः, अतः निमित्ताभावात् अयं गुणः न भवति। यत्र यस्य निमित्तं वर्तते तत्रैव तत् प्रवर्तते, इदानीम् अत्र अस्य निमित्तत्वं नास्ति। एवञ्च यं विधिं प्रत्युपदेशः अनर्थकः, सार्वधातुकार्धधातुकयोः इति गुणविधिं प्रति उपदेशः एकारः अनर्थकः प्रयोजनवान् न। किमर्थं न? तद्विधौ गुणविधौ एकारः न आश्रितः, अतः तत्सूत्रं तत्र न प्रवर्तते, तदेव बाध्यते इति उच्यते। एवञ्च यं विधिं प्रति उपदेशः अनर्थकः सः विधिर्बाध्यते, निमित्ताभावात् न प्रवर्तते, अप्रवृत्तिरेव बाधः इति उच्यते। यस्य विधेः पुनः निमित्तमेव स तु आश्रियते, एचोयवायावः इति विधिं प्रति ऐकारः
निमित्ततया आश्रितः ऐकारः इत्युक्ते ऐकारत्वेन नास्ति एच्त्वे ऐच्त्वेन अस्ति ऐच् इति संज्ञा संज्ञा संज्ञिनं प्रत्यायेति अतः ऐच् इति ऐकारस्यापि संज्ञा इति कृत्वा यस्य विधेः पुनर्निमित्तमेव इत्युक्ते एचोयवायावः इति विधेः ऐकारः निमित्तमेव अतः असौ न बाध्यते किमर्थं तस्मिन् विधौ अयम् आश्रितः इति यद्यपि निमित्तम् इत्युक्तं कार्यमनुभवन् हि कार्यी निमित्ततया नाश्रियते इत्यपि अस्ति किन्तु स्थानिनमपि अत्र निमित्तपदेन वदन्तस्सन्ति अतः यस्मिन् विधौ यः कार्यभागत्वेन न आश्रियते यस्मिन् विधौ यः कार्यभागत्वेन नाश्रियते तत्र सः विधिर्न भवति नाम तमाश्रित्य अयं विधिः नास्ति इति कृत्वा सः विधिः न प्रवर्तते अयमेव बाधः अर्थात् गुणविधिं प्रति ऐकारः स्थानित्वेन नाश्रियते अतः स्थानित्वं तत्र नोक्तम् इति हेतोः तद्विधिः अत्र न प्रवर्तते स एव बाधः किन्तु यस्य विधेः पुनर्निमित्तमेव इत्युक्ते एचोयवायावः इति विधिं प्रति ऐकारः निमित्तमेव इत्युक्ते कार्यभागत्वया ऐकारः आश्रितः अतः तत्र उपदेशस्य सामर्थ्यं न भवति एवञ्च आयादेशः भवति अतः ग्लायति इति रूपं सिद्ध्यति इति तत्र उक्तं तद्वत् प्रकृतेपि ऐका आदेश उपदेशेषिति इत्यत्रापि ईदृशं सामर्थ्यम् अस्माभिः द्रष्टव्यं भवति एवञ्च तथा भवितुम् अर्हति खलु इत्युक्ते तथा नास्ति एकारोच्चारणं लिट् लकारे एतत् एकारस्य श्रवणार्थं तर्हि एकारस्य श्रवणार्थम् इत्युक्ते तर्हि आत्मं भवेत् खलु इत्युक्ते एकारोच्चारणसामर्थ्यात् आत्मं भवतु आत्मन् न भवेत् खलु इति वक्तुं न शक्यते किमर्थम् अत्र अस्मिन् विधौ आदेश उपदेशेष्टि इति विधौ एच् निमित्ततया आश्रितः अतः आत्मन् न भवति इति वक्तुम् उपदेशसामर्थ्यात् आत्मन् न भवति इति वक्तुं न शक्यते किमर्थं तत्र यथा आयादेशविधौ एच् यथा निमित्ततया आश्रितः इत्युक्ते स्थानितया आश्रितः तत्र सः विधिर्न बाधितः तद्वदत्रापि अयं विधिः न बाध्यते एवञ्च लिडादिषु श्रवणम् अस्ति चेदपि उच्चारणसामर्थ्यात् आत्मन् न प्रवर्तते इति वक्तुं न शक्यते तर्हि एतावता ग्रन्थेन किम् आगतम् इत्युक्ते तदर्थस्य प्रतिषेधः वक्तव्यः इति आगतम् अनन्तरम् इतरेतराश्रयञ्च प्रत्यये भाववचनत्वं तस्माच्च प्रत्ययः नाम भाववचनत्वे सिद्धे प्रत्ययः कर्तव्यः किन्तु प्रत्यये भाववचनत्वम् इतरेतराश्रयञ्च भवति का इतरेतराश्रयः प्रत्यये भाववचनत्वम् आश्रियते किन्तु भाववचनत्वम् आश्रित्यैव प्रत्ययः कर्तव्यः तस्माच्च प्रत्ययः उत्पन्नेः प्रत्यये भाववचनत्वं गम्यते स एव च तावत् भाववचनात् उत्पाद्यः एवञ्च तदेतद् इतरेतराश्रयं भवति इतरेतराश्रयाणि कार्याणि न प्रकल्पन्ते इत्युक्तम् प्राक्शास्त्रव्यापारात् समुदायः एव नास्ति शिष्ये इत्यत्र समुदायः तदानीं कुतः अन्वयम् इतरेकाभ्याम् अर्थस्य प्रविभागः अर्थात् अन्वयम् इतरेकाभ्याम् अर्थः कर्तव्यः शास्त्रव्यापारात् पूर्वम् अत्र अयं समुदायः नागतः समुदायः नागतश्चेत् तर्हि अत्र समुदायात् प्रत्ययः इति कथं भवति इति तस्मिंश्चासति भाववचन अपरिज्ञानात् धातुत्वं न व्यवतिष्ठते अतः तस्मिंश्च असति इत्युक्ते अन्वयव्यतिरेकाभ्याम् अर्थस्य प्रविभागः नास्ति चेत् तदानीं धातु प्रकृतिः क्रियां बोधयति इति नैतावता सिद्धं तदानीं भाववचनपरिज्ञानं नास्ति नास्ति चेत् तर्हि प्रत्ययः कथम् इति प्रश्नः सर्वत्र अन्योन्याश्रयेषु इदमेव समाधानं सिद्धं तु नित्यशब्दत्वा अनाश्रित्य भाववचनत्वं प्रत्ययः सिद्धमेतत् कथम् नित्यशब्दत्वात् नित्याशब्दाः नित्येषु च शब्देषु अनाश्रित्यभाववचनत्वं प्रत्ययः उत्पद्यते अयं प्रत्ययः कर्तरि क्रियावाचकत्वम् इत्युक्ते तत् क्रियावाचकत्वम् अनाश्रित्य इत्यस्य कः आशयः इत्युक्ते
व्यवस्थिता एव पचत्यादयः स्मृताः व्यवस्थिताः एव पचत्यादयः नीताः एव संसृष्टार्थाभिधायिनः केवलं उत्प्रेक्ष्य उत्प्रेक्ष्य प्रक्रिया प्रक्रियायाम् अर्थविभागः शब्दविभागस्य उपोध्रियते इति अपोध्रियते इत्यर्थः वस्तुतः पचति इति समुदायः एव प्रयोक्तव्यः किन्तु तत्र उत्प्रेक्ष्य उत्प्रेक्ष्य नाम तत्तदर्थ कल्पनं विधाय अस्माभिः प्रकृतेरयमर्थः प्रत्ययस्य अयमर्थः इति अन्वयव्यतिरेकाभ्यां तदुच्यते प्रक्रियाविभागः अयं सर्वोऽपि किन्तु अयं वास्तविकः न इति पारमार्थिकं तु नाश्रीयते वस्तुतः तत्परमार्थतया नाश्रीयते अन्वयव्यतिरेकाभ्यां परिकल्पितं तु आश्रीयते एव तत्त्वतः हि शब्दान्तराण्येव अर्थान्तरेषु प्रयुज्यन्ते एते शब्दान्तराण्येव अस्माभिः यद्यपि अयं धातुः अयं प्रत्ययः इति उच्यते वस्तुतः अयं समुदायः अन्यः एव केवलधातुरूपात् अथवा केवलप्रत्ययरूपात् अयं समुदायः अन्यः एव वर्तते व्यवस्थिता इति साधुत्वन्वाक् अन्वाख्यानमात्रे शास्त्रव्यापारादि प्रागुक्त प्रणाली सर्वा अपि सिद्धैव न अन्योन्याश्रयः इति भावः साधुत्व अन्वाख्यान मात्रे शास्त्रव्यापारं वर्तते व्यापारः वर्तते अतः प्रागुक्त प्रणाली नाम अन्वयव्यतिरेकाभ्याम् इति यदुच्यते वस्तुतः अन्वयव्यतिरेकाभ्याम् अस्माभिः सः अर्थः उच्यते चेदपि अन्वयव्यतिरेकाभ्यां साधितम् अर्थवत्त्वमादाय तत्र अर्थवत्त्वमस्ति इति तु न मन्तव्यम् अग्रे गच्छतु वृक्षः भविष्यति इति उच्यते वृक्षः भविष्यति इत्युक्ते इदानीं भविष्यति इति वा न एतदनुरोधे अस्य गमनानुरोधेन इदानीमत्र नास्ति इति कृत्वा सः भविष्यति इति उच्यते वृक्षस्तु अस्ति एव अथ विद्यमानस्यैव इदं बोधकं तद्वत् अत्र तु क्रियावाचकत्वम् अस्ति एव इति संसृष्टार्थाभिधायिनः संसृष्टोपस्थापकाः इत्यर्थः धातुसंज्ञार्थं भाववचनत्वस्य आश्रितत्वात् अनाश्रित्या इत्यनुपपन्नम् इत्यतः पारमार्थिकं तु नाश्रीयते किन्तु परिकल्पितत्वं तु परिकल्पितं तद् अर्थवत्त्वं तु आश्रीयते अत एव पञ्चकं प्रातिपदिकार्थः षट्कं प्रातिपदिकार्थः इति पक्षे सुप्रत्ययाः द्योतकाः एवमेव धात्व सर्वेपि धात्वर्थाः एव अत्रापि प्रत्ययाः द्योतकाः एव अत एव अत्र वा तत्र वा तिङ्स्थले वा अथवा सुबन्तस्थले वा द्व्यकयोः इति उभयत्रापि द्योतकेन सह एकवाक्यतां प्राप्नोति नो चेत् किं भवति अत्र वाचकेन एकवाक्यतां प्राप्नोति तत्र द्योतकेन एकवाक्यतां प्राप्नोति इति स्यात् अतः परमार्थतस्तु अखण्डं वाक्यमेव बोधकम् तस्य व्यवहारेण समुदायवृत्तित्वादिति भावः वस्तुतः परमार्थतः अखण्डं वाक्यम् अथवा अखण्डं पदमेव बोधकं चेदपि व्यवहारेण समुदायवृत्तित्वं व्यवहारेण तस्य धातुत्वस्य समुदायवृत्तित्वम् अस्ति वार्तिककृता अनाश्रित्या इत्युक्तेः इति तात्पर्यम् एवञ्च परिकल्पितं इति भाष्यकृता पूर्वम् अन्वयव्यतिरेकाभ्यां धातुरेव क्रियावाचि इत्युक्तेः तद् आश्रीयते इति वस्तुतः तत्र तु क्रियावाचकत्वं तु वस्तुतस्तु परमार्थतस्तु अस्ति एव किन्तु इदानीं तद् आश्रीयते प्रथमभावग्रहणञ्च इदं दूषणवारणम् प्रथमभावग्रहणञ्च वक्तव्यं कर्तव्यं प्रथमं यः भावमाह प्रथमं यः भावमाह शिष्ये इत्यत्र इदानीं दोषः वारितः भवति कथं भवति प्रथमं यः भावम् आह प्रथमं कः भावमाह इत्युक्ते शि ए इत्यनयोर्मध्ये प्रथमतः धातोः ज्ञानं भवति इति कृत्वा नाम प्रकृतिज्ञानं भवति इति कृत्वा प्रथमं भावं शीङ् इत्येव आह अनन्तरमेव तदनुवादकतया अयम् आदेशः भावम् आह अतः तत्र दोषः नास्ति किमर्थं प्रथमं यः वदति स एव धातुः एवञ्च प्रत्ययापेक्षया पूर्वमेव अयं शीङ् इति शब्दः
क्रियां बोधयति अतः अस्यैव धातुत्वम् अयम् अनन्तरं वदति इति कृत्वा ये इति तस्य धातुत्वं नास्ति इति कुतः पुनः प्राथम्यं किं शब्दतः आहोस्वित् अर्थतः किञ्चातः यदि शब्दतः सनादीनां धातुसंज्ञा न प्राप्नोति यदि शब्दतः प्राथम्यम् इति उच्यते चेत् इदानीमपि दोषस्तु अस्ति शिष्ये इत्यत्र वारणं जातं चेदपि अनेन समाधानेन तत्र दोषं वारितं दोषः वारितः भवति किन्तु अत्र पुनः दोषः प्राप्नोति यदि शब्दतः प्राथम्यम् उच्यते तदानीं सनादीनां धातुसंज्ञा न प्राप्नोति किमर्थं सन्प्रत्ययोत्पत्तेः पूर्वं तत्प्रकृतिभूतशब्दः यः धातुत्वेन अभिमतः सः क्रियां प्रथमं बोधयति सन् उत्पत्तेः अनन्तरं तु सन्नन्तेनापि बोध्यते इति चेत् किन्तु अयं द्वितीयः भावः जातः सन्नन्तेन बोध्यमानः भावः अन्यः सः द्वितीयः जातः भवति सनुत्पत्तेः पूर्वं यः अस्ति प्रकृत्यंशे प्रकृतिभागः सः प्रथमं भावम् आह तर्हि प्रथमभावग्रहणं च इत्युक्ते यः प्रथमं भावम् आह यः शब्दः आदौ प्रथमतया भावं व्यापारं बोधयति सः धातुः इत्युक्ते तर्हि सन्नन्तस्य सन् इत्युक्ते केवलं सन्नन्तस्य सनादीनां धातुत्वं न स्यात् नाम सनादीनाम् इत्यनेन सन्नन्तादीनाम् अर्थात् सन्नन्तम् अथवा निजन्तं त्यजन्तम् एवं पुत्रीयति वस्त्रीयति पुत्रीयति इत्यस्ति तर्हि प्रथमं भावमाह यदि शब्दतः सनादीनां धातुसंज्ञा न प्राप्नोति पुत्रीयति वस्त्रीयति इति अथ अर्थतः सिद्धा सनादीनां धातुसंज्ञा किमर्थम् इत्युक्ते पुत्र इति प्रथमं भावं नाह द्वितीयः सन् अनन्तत्वम् अस्ति चेदेव तदानीमेव तस्य धातुत्वमस्ति सिद्धा सनादीनां धातुसंज्ञा स एव तु दोषः इति कः भाववचने तदर्थप्रत्यये प्रतिषेधः इति तर्हि अर्थतः इति चेत् तदानीं किं भवति पुत्रा इति प्रथमं भावं पुत्रीया इत्यत्र पुत्रा इति प्रथमं भावं न आह चेदपि अर्थतः समुदायः प्रथमतः क्रियां भवति अतः तदर्थप्रत्यय प्रतिषेधः इति तस्यापि पुनः निषेधः प्राप्नोति इति एवं तर्हि नापि शब्दतः नाप्यर्थतः किं तर्हि अभिधानतः सुमध्यमे अभिधाने यः प्रथमं भावम् आह तस्य अर्थः उच्यते तदर्थप्रत्ययपरिहारोऽयं तदर्थप्रत्ययप्रतिषेधः इति भाववचने धातौ तदर्थप्रत्ययप्रतिषेधो वक्तव्यः इति यदस्ति तस्य इदं समाधानम् इति प्राथम्यस्य अपेक्षितत्वात् पृच्छति कुतः पुत्रीयति नात्र प्रथमम् उच्चार्यमाणः पुत्रशब्दः भावम् आह किन्तु ततः परं क्यच् प्रत्यये कृते तद् प्रथमं भावम् आह शब्दतः सनाद्यन्ताधातवः इत्यस्य प्रत्याख्यानोऽयं दोषः प्रत्याख्याने अयं दोषः सनाद्यन्ताधातवः इति मास्तु इदमेव लक्षणं तत्रापि धातुत्वं साधयति इति पक्षे तदस्ति इति पक्षे तत्त्वादेव सिद्ध्यति इति अन्यत् यतः तत्र तु क्रियावाचकत्वम् इत्यंशः नोक्तः सनाद्यन्तत्वम् इत्येव अतः यः सन्नन्तः सः धातुः इत्येव प्रत्याख्यानपक्षे तु तस्यापि क्रियावाचकत्वादेव धातुत्वं वक्तव्यं तर्हि प्रथमम् इत्युक्ते पुत्रीया इत्यत्र पुत्र इति क्रियां न बोधयति पुत्र इत्यनेन द्रव्यमेव बोध्यते सिद्धा इति प्रथमः आद्यो भावः अप्रथमेनापि क्यच अभिधीयते भावो प्रथमेनापि इत्यस्ति भाव तत्र अकारप्रश्लेषेण भाव्यते प्रथमः आद्यः भावः अप्रथमेनापि क्यच पुत्र क्या इत्यत्र क्या यच् इति अप्रथमः द्वितीयः शब्दतः एवञ्च प्रथमः आद्यः भावः अप्रथमेनापि नाम द्वितीयेन शब्दतः क्यच अभिधीयते न तु द्वितीयः इति द्वितीयेनापि अभिधीयते न तु द्वितीयः भावः तेन न अभिधीयते इति शिष्ये इत्यत्र तु प्राप्नोति किमर्थं स्वार्थिकेन प्रत्ययेन प्रथमभावः एव भावः अभिधीयते न तु द्वितीयः इति
अत्र दोषः इदानीं बाध्यते किमिति इत्युक्ते अयम् अन्यः भावः न प्रथमं शी इत्यनेन यः भावः अस्ति स एव भावः अयमपि बोधयति एवञ्च तदानीं प्रथमं भावमाह इति कृत्वा धातुत्वं प्राप्नोति प्राप्नोति चेत् तदानीं दोषवारणार्थम् अन्य अनभिहितत्वम् इत्येव वक्तव्यम् स्वार्थिकेन प्रत्ययेन प्रथम एव भावः अभिधीयते न तु द्वितीय स्वार्थिकः इत्युक्ते भावे प्रत्ययः इत्यनेन स्वार्थिकत्वमेव तस्य बोध्यते अभिधानतः अन्येन अनभिहितं भावं यः आह सः धातुः शिष्ये इत्यत्र तु प्रकृत्यभिहितं भावं प्रत्ययः आह इति न तस्य धातुसंज्ञा प्रवृत्तिः अन्य अनभिहितक्रिया षि इत्येव बोधयति अतः ये इति इत्यनेन या क्रिया बोध्यते सा क्रिया अन्य अभिहितक्रिया अतः तत्र धातुत्वं न भवति यथा प्रथमम् अयं राजानं पश्यति इत्यस्य अयमर्थः यद् अन्येन अदृष्टं पश्यति इति प्रथमम् अयं राजानं पश्यति इत्यस्य अन्येन अदृष्टम् अन्येन न दृष्टः राजा तादृशम् अन्येन अदृष्टं तं राजानम् अयं पश्यति तथा इहापि प्राथम्यम् अभिधानक्रियापेक्षम् आश्रियते अन्येभ्यः भावधा भावाभिधायिभ्यः यः प्रथमं भावम् आह भू शी इति ए इति तत्र अन्य अनभिहित क्रियावाचकत्वं तु प्रकृतेरेव वर्तते प्रत्ययस्य नास्ति अतः अत्र आपत्तिः नास्ति सुमध्यमे इति द्वौ शब्दार्थपक्षौ दुष्टत्वात् परित्यज्य उपादीयमानम् अभिधानं मध्यमम् इति व्यपदिश्यते दुष्टत्व अपरित्यज्य उपादीयमानम् अभिधानम् इत्युक्ते तत्र दोषोऽप्यस्ति तथापि आश्रयणमप्यस्ति आश्रयणमप्यस्ति इति कृत्वा तत्र पक्षयोरपि मध्ये मध्यमा इति व्यवहारः उच्यते तदेव निर्दोषत्वात् शोभनत्वेन विशेष्यते इत्युक्ते सुमध्यमे सुमध्यमे अभिधाने इत्युक्ते सर्वेपि क्रियां बोधयन्ति चेत् प्रथमं यः भावमाह इति प्रथमं यः भावमाह यः शब्दः प्रथमतः क्रियां बोधयति इति अतः तत्र तस्य मध्यमत्वम् उच्यते तदेव निर्दोषत्वात् शोभनत्वेन विशेष्यते चिकीर्षति इत्यत्र करोत्यर्थोपसर्जनम् उपसर्जनाम् इच्छाम् अन्येन अभिहितां सन् प्रत्ययः आह इति प्रवर्तते धातुसंज्ञा करोत्यर्थ उपसर्जनाम् इच्छाम् अन्येन अनभिहिताम् तत्र चिकीर्षति इत्यस्य कथम् इत्युक्ते क्रुधातुना बोध्यते कश्चिदर्थः किन्तु तत्र चिकीर्षति इत्यत्र क्रुधातुबोध्या या क्रिया सा अन्या अनन्तरं सन्प्रत्ययबोध्या क्रिया अस्ति सा क्रिया अन्या इच्छारूपा क्रिया अतः अन्येन अनभिहिता एव क्रिया तत्र उच्यते सन्प्रत्ययेन उच्यते अतः तस्य धातुत्वं भवति अत्र पक्षे यथा शिष्ये इति प्रत्ययस्य धातुसंज्ञा न भवति तथा स्वार्थिकानाम् आयादीनामपि न प्राप्नोति इति गोपायति कामयते इति शिष्ये इत्यत्र प्रत्ययस्य धातुसंज्ञा न भवति तद्वत् आयादीनामपि यतः आया इत्यपि स्वार्थिकः प्रत्ययः अस्ति अतः तत्रापि आयादीनामपि यथा शिष्ये इत्यत्र वारणं शिष्ये इत्यत्र वारणं द्वितीयबोधकतया अस्ति नाम क्रियाबोधकः अयं प्रत्ययः द्वितीयः जातः किमर्थं प्रथमः धातुः प्रकृतिः तद्वदत्रापि गोपाया इत्यत्रापि आया इत्यपि स्वार्थे अस्ति चेदपि आदौ तत्र गुप् इति प्रकृतिभागेनैव क्रिया बोधिता इति हेतोः अयं द्वितीयः भवति प्रथमः यः भावम् आह स एव धातुः एवञ्च प्रकृते दोषः वार्यते न प्राप्नोति गोपायति कामयते तदर्थं सनाद्यन्ताधातवः इति पठितव्यमेव किमर्थं चिकीर्षति इत्यत्र भेदः अस्ति
किमर्थं चिकीर्षति इत्यत्र कृधातुवाच्या क्रियान्या प्रकृतिभागवाच्या क्रियान्या एवं प्रत्ययवाच्य क्रिया इच्छारूपा सा अन्या अतः तां क्रियां स एव आह एवं कृधातुवाच्यां क्रियां धातुत्वेन अभिमतां क्रियां तां अयं प्रकृतिभागः एव आह चशब्द चश्रवणे चश्रवणातु दोष समुच्चयः इति भ्रमं प्राप्तं वारयति तदर्थे इति तदर्थ प्रत्यय परिहारः प्रथम भाव ग्रहणं च इत्यस्ति इति कृत्वा अयम् अन्यः विषयः इति न किन्तु पूर्वं यः दोषः उक्तः स एव अत्र परिह्रियते तदर्थ प्रत्यय प्रतिषेधः इति प्रतिषेधः वक्तव्यः इति यः दोषः उक्तः स एव इदानीम् अत्र वार्यते इति वार्तिक कृता धातोः इत्यस्य आत्वे आत्वे नाम आत्मविधायके सम्बन्धाभ्युपगमात् तदुक्तोऽयं परिहारः इत्यर्थः धातोः इत्यस्य आत्वे सम्बन्धाभ्युपगमात् आत्वे सम्बन्ध अभ्युपगमात् एवञ्च धातोः इति अपेक्षते इदानीं तस्य धातुत्वं नास्ति किमर्थं न शिष्ये इत्यत्र आत्मविषये धातोः इत्यस्य सम्बन्धं वार्तिककारः उक्तवान् उक्तवान् चेत् तदानीम् अस्य धातुत्वं नास्ति इदानीम् उक्तया रीत्या किमर्थं न भवति इत्युक्ते अयं द्वितीयः शब्दः जातः शिष्ये इत्यत्र एकारः किमर्थं द्वितीयः इत्युक्ते प्रकृतिः एव प्रथमतः क्रियां बोधयति अनन्तरमेव प्रत्ययः इति कृत्वा अतः तदुक्तोऽयं परिहारः इत्यर्थः ननु स्वभावादेव धातूनां प्रथमं भाववाचित्वे कुत इति हेतुप्रश्नः असङ्गतः तत्र प्राथम्यं तत्र शब्दतः ग्राह्यं वा अर्थतः ग्राह्यं वा इति प्राथम्यम् एव तत् प्राथम्यं वक्तव्यम् अपेक्ष नाम प्राथम्यम् इत्युक्ते किमपेक्षं प्राथम्यं किम् अपेक्ष्य इदं प्राथम्यम् उच्यते शब्दमपेक्ष्य इदं प्राथम्यम् उच्यते वा अथवा अर्थम् अपेक्ष्य प्राथम्यम् उच्यते वा इति तत्र प्रश्नः सङ्गच्छते नाम द्विविधकोटिः उक्ता एवञ्च प्राथम्यस्य अवधिविषयः प्रश्नः इति भावः प्रथमश्चासौ भाववचनश्च इति विग्रहे प्रथमम् उच्चार्यमाणः सन् भावमाह इत्यर्थे शब्दतः प्राथम्यम् प्रथमश्चासौ भाववचनश्च नाम प्रथमवारमेव भावं बोधयति नाम प्रथममेव भावं बोधयति प्रथमस्य भावस्य वचनः इति विग्रहे अर्थतः द्वितीये अर्थतः सादृश्यं द्वयोर्मध्ये प्रथमं पूर्वकालं भाववचनम् इति विग्रहे विस्पष्टपटुत्वपटुवत् समासे अभिधानतः स्वयं प्रथमः प्रथमो वा प्रथमम् अप्रथमं वा भावम् अन्येभ्यः पूर्वम् आह इत्यर्थात् इति बोध्यम् इति प्रथमस्य भावस्य वचनः इति विग्रहे अर्थतः द्वयोर्मध्ये प्रथमं पूर्वकालं भाववचनम् इति विग्रहे विस्पष्टपटुवत् समासे विस्पष्टपटुः इत्यत्र मयूरविंशकादित्वात् समासः उच्यते तद्वद् अत्रापि स एव समासः आश्रयणीयः किमिति प्रथमं पूर्वकालं भावं वदति इति चेत् भाव इत्यस्य प्रथम इति इत्यनेन सह साकाङ्क्षितत्वमस्ति इति कृत्वा तत्र समासः न स्यात् अतः विस्पष्टपटवत् समासः इत्यनेन मयूरविंशकादित्ववत् कल्पनं कर्तव्यम् एवञ्च स्वयं प्रथमः प्रथमो वा प्रथमम् अप्रथमं वा भावम् स्वयं प्रथमो वा भवतु अप्रथमो वा भवतु किन्तु प्रथमं भावं यः आह अन्येभ्यः इति कृत्वा प्रथमः इत्यर्थः उच्यते यद्यपि तिङपेक्षया क्यजपि प्रथमः तथापि तस्य गौणं प्राथम्यम् इति भावः तत्र तिङपेक्षया क्यच् यत्र यतः क्यच् अनन्तरं तिङ्प्रत्ययः उच्यते क्यजन्तात् यदा प्रत्ययः क्रियते अतः तिङपेक्षया क्यजपि प्रथमः तथापि तस्य गौणं प्राथम्यम् इति भावः इति
न च ख्यजन्तस्य तिङपेक्षया मुख्यमेव प्राथम्यम् इति. ख्यजन्तस्य तिङपेक्षया मुख्यमेव प्राथम्यम् इति कथं? तत् न सम्भवति खलु इति उच्यते. तत् कथम् इत्युक्ते पुत्रः इच्छा आश्रयः इत्यर्थत्रयावभासेन खण्डत्रयस्यैव कारणात् इति तत्त्वम्. पुत्र पुत्री यदि इत्यत्र पुत्रः इच्छा आश्रयः इति भवति. अतः तत्र तिङपेक्षया मुख्यमेव प्राथम्यम् अस्ति इति. अथ अर्थात् पूर्वापेक्षया प्रातिपदिकापेक्षया क्रियावाचकत्वं नास्ति इत्यस्ति चेदपि प्रातिपदिकमपि द्रव्यं बोधयति, अनन्तरं तिप्रत्ययः अपि द्रव्यं बोधयति. तर्हि मध्ये विद्यमानस्य कथं तत् प्राथम्यम् इत्युक्ते प्रथमापेक्षया द्वितीयत्वम् अस्ति चेदपि तृतीयतिङपेक्षया तस्य पूर्वतः उपस्थितिरस्ति इति कृत्वा तत्र प्राथम्यं भवितुमर्हति. अत्र किमर्थं सनाद्यन्ताधातवः इत्यत्र क्रियावाचकत्वम् इत्यादिकं नाश्रितं खलु? तर्हि प्रकृते तत् किमर्थम् एवमुच्यते इत्युक्ते तत् प्रत्याख्यानपक्षे इदम् इति कैयटेनोक्तं, तदुच्यते. ननु सनाद्यन्ताः इति तस्य धातुत्वं सिद्धम्, अतः सनाद्यन्ताः. भाववचनाः इति लक्षणे सनाद्यन्ता नाम क्यनेनैव धातुत्वसिद्धौ, तत् सूत्रमेव प्रत्याख्येयम् इति भावः. यदि अनेनैव लक्षणेन तेषामपि सिद्ध्यति चेत् तदानीं तत् सूत्रं प्रत्याख्यातुं शक्यते इत्याशयेन तत्र सनाद्यन्तस्थले उक्तं. तदेव कैयटः अपि उक्तवान् क्यचयति इति. लक्षणे भाववचनः तदन्तश्च गृह्यते इति तदन्तस्य धातुत्वसिद्धिः इति भावः. भाववचनः तदन्तश्च भाववचनः तदन्तश्च गृह्यते इति कृत्वा क्यच् स्थले. इदानीं पुत्रीया इत्यत्र भाववाचकत्वं तु क्यच् प्रत्ययैव क्यच् प्रत्ययस्यैव अस्ति. तर्हि इदानीं क्यच् मात्रस्य धातुत्वं वा इति चेत् तत्र तदन्तस्य इति उच्यते. यतः क्यच् इति तु प्रत्ययः, अतः प्रत्ययकिरणपरिभाषया तदन्तस्य. एवञ्च भवति इत्यादिषु भू इत्यस्य तदन्तस्य न, केवलं भाववचनस्य. अत्र पुत्रीया इत्यत्र तु भाववचनान्तस्य धातुत्वम् उच्यते, तस्य प्रत्ययत्वात्. प्रथममयं राजानमिति, प्रथममयमेव राजानम् इत्यर्थः. प्रथममेव राजानम् इत्युक्ते प्रथमम् अयमेव राजानं पश्यति. तद्वत् प्रथमम् अयमेव क्रियाम् आह इत्युक्ते शी इत्येव क्रियाम् आह, ए इति प्रथमं क्रियां न आह इति कृत्वा तत्र दोषवारणम्. ननु अस्य पक्षस्य अन्त्यत्वात् मध्यमः इति अयुक्तम्, अतः द्वौ इति. उभय अस्पृष्टे मध्यस्थः इति व्यवहारात् प्रागुक्तदोषद्वय अस्पर्शेन अयं मध्यमः इति. अयं मध्यमः सुमध्यमः इत्युक्ते नापि शब्दतः नाप्यर्थतः इति, किन्तु अभिधानतः. एवञ्च अभिधानतः इत्यनेन बोध कथनतः, यः प्रथमं क्रियाम् आह सः इति. एवञ्च शब्दतोपि न अर्थतोपि न, किन्तु अभिधानतः कथनम् इति. केवलं शब्दः अपि अत्र न गृह्यते, अर्थोपि न गृह्यते. शब्दतः प्राथम्यमपि न गृह्यते, अर्थतः अपि प्राथम्यं न गृह्यते, किन्तु यः तथा बोधयति सः इति. अतः उभयोः अस्पृष्टत्वम् अस्ति इति. अभिधानतः कथनतः बोधकत्वं तत्र विवक्षितम्. इच्छाम् अन्येन इत्युक्तं नाम चिकीर्षति इत्यत्र तु करोत्यर्थोपसर्जनाम् इच्छाम् अन्येन अभिहित अन्येन अनभिहितां सन् प्रत्ययः आह इति कृत्वा तत्र इत्युक्ते चिकीर्ष इत्यत्र क्रुधातुः क्रुधात्वर्थं क्रिया सामान्यं बोधयति, अथवा करणरूपं दुग्करणे इति करणरूपक्रियां बोधयति. अनन्तरं सन्प्रत्ययः इच्छां बोधयति. तदानीम् उच्यते सन्प्रत्ययस्य इच्छा इति यः अर्थः अस्ति सः अर्थः अन्येन न बोधितः इति कृत्वा तस्यापि प्रथमभाववाचकत्वम् अस्ति. किन्तु तदन्तस्यापि सनः प्रत्ययत्वा तदन्तस्यापि एतत् धातुसंज्ञा अस्ति इति कृत्वा तत्र धातुत्वम् अस्माभिः वर्तते.
एवं प्रतीशिषति इत्यादावपि प्रकृत्यर्थ अतिरिक्तां तद्विषयां इच्छां अन्येन अनभिहितामेव सन् आह। तर्हि चिकीर्षति इत्यत्र तु कृधातुवाच्या क्रिया अन्या, सन् प्रत्ययवाच्या क्रिया इच्छा इयमन्या। अतः तत्र कथंचित् भेदः उच्यते चेदपि प्रतीशिषति इति प्रति इति उपसर्गपूर्वक इषधातोः अयं सन् प्रत्ययः एशिषति इति। तर्हि एशिषति प्रतीशिषति प्रतीशिषति इत्यत्र इषधातोः सन् प्रत्ययः क्रियते इच्छायां, नाम इच्छाम् इच्छति इति। वस्तुतः ईदृशः प्रयोगः न भवति, यतः इच्छा केवलं अदृष्टेनैव भवति इति उच्यते। इच्छा कृतिजन्या न, इच्छा यतः ज्ञान इच्छा कृतयः इति अस्ति, ज्ञानेन इच्छा जायते, इच्छया कृतिर्भवति प्रयत्नः मानसः भावः, ततः परं प्रवृत्तिर्भवति इति क्रमः। अतः इच्छा इच्छा इच्छां कथं जनयति इति प्रश्नः। इच्छा कथञ्चित् अन्येन न जाता भवति, नाम कृत्या इच्छा न भवति। किमर्थम्? इच्छानन्तरमेव कृतिर्भवति। अतः इच्छा जायते तावदेव, इच्छायाः इच्छा यत्नेन न भवति। इदानीं प्रतीशिषति प्रतीशिषति इत्यत्र किं जातम्? इच्छाम् इच्छति इत्यर्थः। तर्हि इच्छाम् इच्छति इति अयं प्रयोग एव कथं भवति इति प्रश्ने तत्र सन्नन्त सन्सूत्रे इति भाति कैयकेन उक्तं, मया अर्थतः अनूद्यते। यदा आलस्यादिना अध्ययनतः दूरं गतस्य इच्छाविषयिणी एव इच्छा भवति, तदानीं प्रतीशिषति इति भवति। एवम् इच्छाविषयिणी इच्छा इति कथं भवति इत्युक्ते आलस्यादिना अध्ययनतः दूरं गतः, अद्य आरभ्य अवश्यं पठनीयमेव मया, अलारं न नोदनीयम्, अलारः अला सः शब्दं करोति चेत् तदानीमेव उत्थातव्यम् इति अध्ययनविषयिणीम् इच्छामेव इच्छति कदाचित्, तदानीं प्रतीशिषति इति इत्यादिकं रूपं भवति। तर्हि इदानीं किं जातम् इत्युक्ते अध्ययनविषयिणी इच्छा अन्या, एतादृश इच्छाविषयिणी इच्छा अन्या, अतः अत्रापि भिन्ना एव इच्छा अस्ति। यथा चिकीर्षति इत्यत्र कृधातुवाच्यक्रिया करणरूपा या क्रिया वर्तते सा अन्या, सन् प्रत्ययवाच्या क्रिया अन्या इत्युक्तं। तद्वद् अत्रापि अध्ययनादिविषयिणी इच्छा अन्या, तद् इच्छाविषयिणी इच्छापि अन्या इति। अत इच्छा अन्येन न जायते इति यद् इतरैरुच्यते तद् वैयाकरणैः न स्वीक्रियते, यतः इच्छाविषयिणीमपि इच्छां कदाचित् प्राप्तुम् इच्छति कश्चित् जनः। अतः नो चेत् एषिषति इत्यादि प्रयोगाः न स्युः। एवञ्च इदानीं किं जातं? प्रतीशिषिषति इत्यादावपि प्रकृत्यर्थ अतिरिक्तां तद्विषयाम् इच्छाम् अन्येन अनभिहितायाम्। प्रकृत्यर्थ इच्छा अन्या, सा इच्छा किं विषयिणी इत्युक्ते अध्ययनादिविषयिणी इच्छा। अनन्तरं सम्प्रत्ययबोध्या इच्छा का इत्युक्ते इच्छाविषयिणी इच्छा सा। अतः अत्रापि भेदः अस्ति इति कृत्वा तत्र प्राथम्यं नाम प्रकृतिवाच्य क्रिया अन्या सापि प्रथमा एव, अतः तस्याः तत्र धातुत्वम्। अनन्तरं सम्प्रत्यये कृते इयम् इच्छा सम्प्रत्ययबोध्या इच्छारूपा इच्छा इच्छाविषयिणी इच्छा या इच्छारूपा सा अन्या इति कृत्वा सापि प्रथमम् एव, अर्थात् सन्प्रत्ययेन सन्प्रत्ययः एव ताम् इच्छाम् इच्छाविषयिणीम् इच्छाम् प्रथमं सन्प्रत्ययः आह प्रथम, यतः इच्छाविषयिणीम् इच्छाविषयिणीम् इच्छां बोधयितुम् अन्या शब्दसामग्री अत्र नास्ति नास्ति इति कृत्वा तत्रापि प्रथमं
तादृशीं तादृशरूपं भावं यः आह इत्युक्ते सन्प्रत्ययः आह अतः तत्रापि तदन्तस्य प्रत्ययग्रहणपरिभाषया तदन्तस्य धातुत्वम् अतः प्रतीशिष इत्यस्य धातुत्वम् अतः प्रतीशिषति इति रूपं सिध्यति इति अवगन्तव्यम्। आयादीनामपि इति तदन्तानाम् इत्यर्थः। आयादीनां धातुत्वम् इत्यत्र केवलम् आयादीनां धातुत्वं न आयाद्यन्तानां धातुत्वम्। इह ये एव भाववचने धातौ दोषाः ते एव क्रियावचनेऽपि तत्र त एव परिहाराः। तदर्थप्रत्यये प्रतिषेधः इतरेतराश्रयम् इत्युक्तम्। प्रथमभावग्रहणञ्च इति सिद्धं तु नित्यशब्दत्वादिति इति नाम तदर्थप्रत्यये प्रतिषेधो वक्तव्यः इत्युक्तम्। क्रियावचने धातुः क्रियावचनो धातुः इति लक्षणेऽपि तदर्थप्रत्ययस्य प्रतिषेधो वक्तव्यः इति सोऽपि वक्तव्यः। एवम् इतरेतराश्रयः इति भाववचने धातुः इति भाववचनो धातुः इति वक्षेयः दोषः तत्र नित्यशब्दत्वेन परिहारः इति एतत् उभयत्रापि समानमेव वर्तते इति। केवलं प्रथमभावग्रहणम् अपनीय प्रथमक्रियाग्रहणं च इति क्रियाग्रहणं कर्तव्यम्। प्रथम अत्र प्रथमभावग्रहणञ्च इत्यत्र प्रथमक्रियाग्रहणञ्च इति वक्तव्यम्। अतः क्रियावचनो धातुः इति वा भाववचनो धातुः इति वा तदानीं तदर्थकप्रत्यये अतिप्रसक्तिः एवम् अन्योन्याश्रयः अस्ति। एवं क्रियावचनो धातुः इति पक्षेपि त एव दोषाः ते एव परिहाराः इदानीम् उक्ताः एव परिहाराः। क्रियावचनपक्षे प्रथमभावपदस्य अन्वयात् त एव परिहाराः इत्यसङ्गतम् अत आह तदर्थेति इति तदर्थप्रत्यये प्रतिषेधः इति। भिदादीनामपि विभागफलकव्यापारवाचित्वात् क्रियावाचित्वम् अस्त्येव। भिदः भेदः इत्यादिषु विभागफलकव्यापारवाचित्वम् अस्ति। विभागानुकूलव्यापारः इति उच्यते अतः तत्रापि क्रियावाचकत्वम् अस्ति प्रत्ययस्य। तत्रापि अयमेव किमिति घञ् प्रत्ययः भेदः इत्यत्र। तत्र प्रथमं कः भावमाह इत्युक्ते तत्र भिदधातुः नाम भिद् इति प्रकृतिरेव भावं प्रथममाह प्रथमं वदति। अनन्तरमेव प्रत्ययः इममर्थम् अनुवदति अतः अयं प्रत्ययः द्वितीयः जातः अतः तद्वदेव परिहारः द्रष्टव्यः। अभावोऽपि सूक्ष्मावस्था सूक्ष्मावस्थसत्तैव इति अभाववाचिनामपि भाववचनत्वम् अभावस्य अलीकत्वाभ्युपगमात् इति बोध्यम्। अभावः अपि सूक्ष्मावस्थसत्तैव भवति इति वैयाकरणैरपि अवसाने परे इति उच्यते। तर्हि अवसाने परे इति चेत् औपश्लेषकाधिकरणम् उच्यते औपश्लेष उपश्लेषस्य सम्बन्धः। एवञ्च सोऽपि कश्चित् सूक्ष्मतया अस्ति इति स्वीकर्तव्यम् अतः सोऽपि अभावः अपि कश्चित् भावः इति उच्यते उत्पाद्यते इति कृत्वा। तत्रेदम् अपरिहितुम् अस्ति भवति विद्यतीनां धातुत्वम् इति वस्तुतः परिहृतं किन्तु येन सामानाधिकरण्येन तत् क्रियावाचकत्वं साधितं पूर्वं करोति सामानाधिकरण्यं तथाविध सामानाधिकरण्येन तु अत्र क्रियावाचकत्वं नागच्छति खलु इति पुनः आक्षेपः उक्तः। अस्ति भवति विद्यतीनां धातुत्वं किं करोति इति प्रश्ने अस्त्यादिभिः प्रतिवचन अभावात् अक्रियावचनत्वम् एषाम् इति मन्यते। किं करोति इत्युक्ते यथा पचति इति उच्यते तद्वत् किं करोति इत्युक्ते अस्ति इति नास्ति इति कृत्वा अत एव भाववचनो धातुः इति पर्यन्तं गतम्। तर्हि इदं तु अपरिहृतमेव भाववचने धातुः इति इत्यनेन न करोति सामानाधिकरण्यं तथा नास्ति इति। यच्चापि उक्तम् इह सर्वेषु साधनेषु सन्निहितेषु कदाचित् पचति इत्येतद् भवति कदाचिन्नेति तद् अस्त्यादिषु नास्ति। इदमपि इह सर्वेषु सन्निहितेषु कारकेषु कदाचित् पचति इत्येतद् भवति कदाचित् पचति इत्येतन्न भवति इत्युक्तम्। नाम कारकाणि सन्ति चेदपि कदाचिदेव पचति इति उच्यते तद्वद् इदानीम् अस्त्यादिभिः एवं वक्तुं न शक्यते। किमर्थं
सर्वेषु सन् सर्वेषु कारकेषु सन्निहितेषु कदाचित् अस्ति इत्येतत् भवति, कदाचित् नास्ति इति वक्तुं न शक्यते, सर्वदा अस्ति इत्येव भवति। अतः तल्लक्षणानुरोधेनापि एतेषां नाम सर्वेषु सन्निहितेषु कारकेषु कदाचित् पचति इत्येतत् भवति, येन कदाचित् पचति इत्येतत् भवति, कदाचित् न पचति इत्येतत् भवति, तत् क्रिया इत्युक्तं पूर्वम्। इदानीं तथा अत्र सर्वेषु कारकेषु सन्निहितेषु कदाचित् अस्ति इत्येतत् भवति, कदाचित् नास्ति इत्येतत् भवति इति वक्तुं न शक्यते। किमर्थम्? असधातुना सर्वदा स्थितिरेव बोध्यते इति। अतः तेन तदनुरोधेनापि अत्र क्रियात्वं न प्राप्नोति, धातुत्वं न प्राप्नोति इति। यच्चाप्युक्तं यः सर्वेषु साधनेषु सन्निहितेषु कदाचित् पचति इत्येतत् भवति, कदाचित् नेति, तद् अस्त्यादिषु नास्ति। न ह्यस्ति इति कदाचित् भवति, न हि अस्ति इति कदाचित् भवति इति नास्ति, किन्तु सर्वदा एव भवति इति पाकादिभिर्वैषम्यम्। यथा च पचति तराम् इति प्रकर्षः भवति, न एवम् अस्ति तराम् इति। एवं तत्र कदाचित् पचति तराम् इति पाकक्रियायाः प्रकर्षः अस्ति, पाकक्रियायाः प्रकर्षः अद्रव्यप्रकर्षे इत्युच्यते, तिङन्तात्तरप्रत्ययः। तर्हि पचति तराम् इत्यत्र तरप्रत्ययबोध्यः प्रकर्षः क्रियाकृतः न तु द्रव्यकृतः। एवञ्च क्रियाकृतः प्रकर्षः प्रकृते आश्रियते, एवञ्च अतिशयेन पाकाश्रयः तत्र बोध्यते, नाम अतिशयितः यः पाकः सः बोध्यते। तर्हि तथा प्रकर्षः अत्र वक्तुं न शक्यते। अस्ति इत्युक्ते अस्ति तराम् इति नोच्यते। किमर्थं नोच्यते? भारवः तत्र श्वशुरगृहे अस्ति तराम् इत्युक्ते अतिशयिततया अस्ति, नाम अधिकं कालं यावत् तत्र अवात्सीत्, अतः तथा किमर्थं न भवति इत्यपि चिन्तनीयं, नास्ति इति तु उच्यते। तत्र क्रियावचनो धातुः इति लक्षणे क्रियावचनत्व अभावात् अप्राप्तं धातुत्वम् अस्त्यादीनाम् इति भावः। क्रियावचनो धातुः इति लक्षणे क्रियावचन वचनत्व अभावः अस्ति। किमर्थम् इत्युक्ते अस्ति भवति इत्यत्र परिस्पन्दः नास्ति इति। अतः अप्राप्तं धातुत्वम् अस्त्यादीनाम्। इदानीं तत्र सामानाधिकरण्यं यथा उच्यते तथा वक्तुं न शक्यते। यथा प्रकर्षः इत्रत्र क्रियासु अस्ति तथा अस्ति इत्यादिषु वक्तुं न शक्यते। एवं सर्वेषु साधनेषु सन्निहितेषु इति तदनुरोधेनापि एतेषु वक्तुं न शक्यते इति कृत्वा धातुत्वं न प्राप्नोति इति। किमर्थम् अक्रियात्वं तेषाम् इत्युक्ते किं करोति इति, ब्रह्मास्ति किमस्ति, किं करोति प्रश्ने, किं करोति इति प्रश्ने अस्त्याद्भिः प्रचन प्रतिवचन अभावात् अक्रियावचनत्वम् येषाम् इति मन्यते इत्युक्तम्। ततः परं किमस्ति? न ह्यस्ति इति तदुच्यते। किं करोति इति? न ह्यस्ति इति साधनसन्निधाने अस्ति इति, कदाचित् भवति इति न, अपि तु सर्वदा भवत्येवेत्यन्यः इत्यन्वयः। साधनसन्निधाने कदाचित् अस्ति कदाचित् नास्ति इति वक्तुं न शक्यते, सर्वदा अस्ति इत्येव उच्यते। यतः साधनम् अस्ति चेत् कर्तृरूपसाधनं सोऽप्यस्ति इत्येव, किन्तु साधनम् अस्ति चेदपि पचति इति नास्ति, किन्तु साधनम् अस्ति चेदपि साधनम् अस्ति चेत् अस्ति इति उच्यते, एवं साधनं नास्ति चेत् नास्ति इत्येव उच्यते। अतः सर्वेषु साधनेषु सन्निहितेषु सत्सु कदाचित् पचति इत्येतत् उच्यते, कदाचित् पचति इत्येतत् नोच्यते साधनेषु सत्सु। तद्वद् अत्र वक्तुं न शक्यते। सर्वेषु साधनेषु सत्सु अस्ति इत्युच्यते, कदाचित् अस्ति इति न उच्यते इति नोच्यते। किमर्थं? सर्वदा अस्ति इत्येव उच्यते, साधनम् अस्ति चेत् क्रिया अस्ति कृत्वा। तस्य परिहारः उच्यते। परिहारः तन्मुखादेव परिहारं वाचयितुं इदानीं भाष्यकाराः पृच्छन्तस्सन्ति। कां पुनः क्रियां भवान् मत्वा अस्ति भवति विद्यतीनां धातुसंज्ञा न प्राप्नोति।
कियत् देवदत्तः कांस्यपात्र्यां पाणिना ओदनं भुङ्क्ते। इमं विषयं अग्रे पठामः। तैः यूकेवी शर्मभिः किमपि प्रष्टुमिष्टं न सन्ति वा आचार्याः? नमांसि। वदन्ति इति वादयः इति एकवारं श्रुतम्, अनन्तरं वदन्ति इति त्वं वादयन्ति इत्यपि श्रुतं। सत्यं निजन्तात् चेत् वादयन्ति इति। एवम् एवं तत्र निजन्तात् वादयन्ति नाम बोधयन्ति इत्यर्थः। एवम् एवम् एवं उभयथापि तत्र उक्तम्। अत्र तु ई प्रत्ययः औणादिकः कर्तरि इत्युक्तम्। एवम् एवं वदन्ति इति भुवं सत्तां वदन्ति इत्यर्थश्चेत् तदानीम् औणादिकः इयं प्रत्ययः। एवम् एवं धन्यवादः। सत्तां वादयन्ति इत्युक्ते इतोपि कश्चित् प्रयोज्यः स्वीकर्तव्यः भवति, यः अवबोद्धः अस्ति सः, तमादाय चेत् वादयन्ति इति निजन्तादपि वक्तुं शक्यते। अपि च इच्छाविषयिणि इच्छाविषये मया एवं चिन्तितं, तत् सङ्गच्छते वा न वा इति कृपया भवद्भिः श्रूयताम्। तत्र लोके कस्मिंश्चन कर्मणि प्रवर्तनाय तद्विषयिणि इच्छा अनिवार्या भवति। इच्छा अनिवार्या, किन्तु इच्छाविषयिणि इच्छा अप्रसिद्धा। तस्मिन्नेव विषये कथयितुम् इच्छामि। इदानीं धनसम्पादने मम इच्छा एव नास्ति चेत् धनविषयिणी इच्छा मम मयि जायताम् इति प्रथमतः तद्विषयिणी इच्छा इच्छाविषये न श्रुतः। अयि भोः, मया एवम् उच्यते, धनसम्पादने यदि मम मतिः एव नास्ति चेत्, इच्छा एव नास्ति चेत्, धनसम्पादना अनन्तरं धनसम्पादनम् इत्यादिककर्म कथं सम्पादनीयम्, एवं सम्पादनीयम् इति अग्रे विचार्यते। इदानीं मयि धनं सम्पाद्यताम् इति तद्विषयिणी इच्छा जायताम् इत्यपि इच्छाविषयिणी इच्छा एव खलु इति लोके तादृशीः इच्छाः अपि वयं पश्यामः खलु इति मम अस्ति स्वारस्यम् अस्ति वा न वा न जाने। धनसम्पादनविषयिणी इच्छा भवति, किन्तु तद् इच्छाविषयिणी इच्छा इत्युक्ते इच्छामेव इच्छामि इति, एवम् इच्छामेव इच्छामि इति, यतः इच्छा आकारः कथमस्ति, ज्ञानम् इच्छा कृतिः इति उच्यते। एवमेवं तर्हि आदौ यत्किञ्चित् विषयकं सामान्यं ज्ञानं भवति, अनन्तरम् इच्छा तु अदृष्टेनैव भवति। यत्र यत्र ज्ञानमस्ति तत्र तत्र सर्वत्रापि इच्छा भवति इति वक्तुं न शक्यते। एवं व्याप्तिर्नास्ति, इच्छया प्रवृत्तिर्जायते, एवं क्रमः अस्ति। अतः तत्र तैः किमुच्यते, इच्छाविषयक इच्छा इति अप्रसिद्धा इति उच्यते। किन्तु तेषामपि अस्ति तद् किंवंशे अथाङ्गराजादवतार्यचक्षुर्याहीति जन्यामवदत् कुमारी, नासौ न काम्यो न च वेद सम्यग् द्रष्टुं न सा भिन्नरुचिर्हि लोकः इति। अङ्गराजस्य विवरणं सर्वम् उक्तं तत्र प्रियं मदय। तर्हि सर्वं दृष्ट्वा सा इन्दुमती एवं तद्विषयकविवरणं सर्वं श्रुत्वा अथाङ्गराजात् अवतार्य चक्षुः तं दृष्टवती सा इन्दुमती। तं दृष्ट्वा याहीति जन्यामवदत् कुमारी, अग्रे चलतु इति उक्तवती। तर्हि असौ नकाम्यः इति न, अयं परिणेतुं न योग्यः न इति न, किन्तु भिन्नरुचिः, एवञ्च किन्तु इच्छा नास्ति।
एवञ्च इदानीं किं जातम् इत्युक्ते इच्छा अदृष्टवशात् जायते इति उच्यते तैः. इदानीं ज्ञानमस्ति अपि च सः एतावतः राज्यस्य सः राजा अस्ति एवं तस्य ईदृशं बलमस्ति तस्य तावत् तावान् पराक्रमः अस्ति एवं तस्य एतावती सम्पदस्ति एतत् सर्वम् उक्तवती तत् सर्वं श्रुत्वापि अग्रे गच्छतु इत्युक्तवती सा इन्दुमती. तर्हि इदानीं किं जातम् इच्छा केवलं ज्ञानमस्ति इत्येतावता भवति इति वक्तुं न शक्यते. इच्छा अदृष्टवशादेव जायते इति तेषाम् आशयः. किन्तु अत एव कैयटः उक्तवान् यदा आलस्यादिना अध्ययनतः विप्रकृष्टं गतस्य नाम तद्विषयिणी इच्छा सामान्यतः अस्ति. तदेव प्रातःकाले पञ्चवादने एतत् घटीयन्त्रं शब्दः करोति चेदपि अनुत्थाय एवमेव तदा नोद्यते. अतः तदानीं किं क्रियते नाम इच्छा तत्र अध्ययने इच्छा अस्ति चेदपि आलस्यमस्ति. अतः आलस्यादिना अध्ययनतः दूरं गतस्य एवं कञ्चन कालं कृतवान् ततः परं किं एवं न मया अध्ययनविषये अध्ययनं तु कर्तव्यमेव इत्युक्ते अध्ययनविषयिणीम् इच्छामेव अहम् इच्छेयम् इति कृत्वा तदानीं तद्विषयिणी इच्छा भवति इति. इच्छा अस्ति इत्युक्ते कथम् इच्छा अवगन्तव्या इत्युक्ते इच्छा प्रवृत्त्या अवगन्तव्या. तत्रापि सफलप्रवृत्त्या इच्छा अवगन्तव्या. नो चेत् किं भवति केवलम् इच्छा अस्ति इति चेत् इच्छा तु सर्वस्यापि भवति किन्तु तद्विषयसफलप्रवृत्त्या एव सा इच्छा स्पष्टतया ज्ञायते. नो चेत् स्वरूपतः इच्छा इत्यपि भवति सर्वेषामपि स्वरूपतः इच्छा भवति अहं प्रधानी भवेयम् इति सर्वस्यापि इच्छा भवेत् किन्तु तद्विषयिणी प्रवृत्तिः तत्प्रवृत्त्या इयमिच्छा अवगन्तव्या. तत्र यदा आलस्यादिना दूरङ्गतत्वं भवति तदानीम् एवं सम्भवति इति तु कैयटेनोक्तम्. एवं भवद्भिः अपि सम्पादनकर्मणि इच्छा भवेत् इति चेत् इच्छा अस्ति किन्तु सा इच्छा कथम् अस्माभिरवगन्तव्या इत्युक्ते तद् इच्छाजन्यप्रवृत्त्या तदवगन्तव्यं. तत् प्रवृत्तिः कदाचित् किं भवति आलस्यादिना दूरङ्गता भवति तदानीं तद् इच्छामेव इच्छति इति रीतिं दर्शितवान्. अत्रापि पठनविषयिण्याः इच्छायाः अदृष्टमेव कारणं वक्तव्यं स्यात्. सर्वत्रापि इच्छा किमर्थं भवति इत्युक्ते इच्छा पापेन वा पुण्येन वा भवति अदृष्टम् इत्युक्ते उभयम्. अतः तत्र इच्छायाः अन्यत् कारणं न भवति. धन्यवादः. अस्तु. योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि. प्रणमाम्यहम् सा